इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका वन्दना कश्यपः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य सबलम् अवदत् यत् भारतं स्वभविष्यस्य विकासे सहकारितायाः बृहत्तमां भूमिकां पश्यति इति। श्रीमोदी अद्य भारत मण्डपस्थाने ICA वैश्विक सहकारिता सम्मेलनस्य उद्घाटनं कृतवान्। एकं विशिष्टं व्यवसायी समूहं विरुध्य उत्कोचस्य आरोपान् अन्यान् च प्रसंगान् आलक्ष्य विपक्षदलस्य कृतकोलाहलस्य मध्ये संसद उभयोः सदनयोः उपवेशनम् अद्य आदिनं यावत् स्थगितं जातम्। प्रधानमन्त्री नरेन्द्र मोदी आशां प्रकटितवान् यत् संसदः शीतकालिकं सत्रं लाभकारी भविष्यति, अपि च रचनात्मकं विचारविमर्शम् अपि भविष्यति। अंगीकृतस्य संविधानस्य 75तमस्य वर्षस्य उपलक्ष्ये संविधान समारोहः श्वः आरप्स्यते। अपि च ऑस्ट्रेलिया देशस्य पर्थ स्थले बॉर्डर गावस्कर ट्रॉफी प्रतियोगितायाः क्रिकेट निकष स्पर्धायां भारतेन ऑस्ट्रेलिया दलेन 95+200 धावनाङ्कैः विजयः प्राप्तम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य सबलम् अवदत् यत् भारतं स्वः भविष्यस्य विकासे सहकारितायाः बृहत्तमां भूमिकां पश्यति इति। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याः भारत मण्डपस्थाने ICA वैश्विक सहकारिता सम्मेलनस्य उद्घाटनं कृतवान्। उक्तवान् च यत् भारत में इस समय हम कोऑपरेटिव मूवमेंट का नया विस्तार दे रहे हैं। मुझे पूरा विश्वास है इस कॉन्फ्रेंस के माध्यम से भारत की फ्यूचर कोऑपरेटिव जर्नी के लिए जरूरी इंसाइट मिलेगी और साथ ही भारत के अनुभवों से ग्लोबल कोऑपरेटिव मूवमेंट को भी 21st सेंचुरी के नए टूल्स मिलेंगे, नई स्पिरिट मिलेगी। अन्ताराष्ट्रिय सहकारी संयुतेः 2013-100 इतिवृत्ते प्रथमं वारं वैश्विक सहकारी सम्मेलनस्य सामान्य सभायाः च आयोजनं भारते क्रियते। अत्र अवसरे श्रीमोदी 25+200 अन्ताराष्ट्रिय सहकारिता वर्षे स्मारक प्रैस्य पत्रम् अपि विमोचितवान्। एतस्मिन् सम्मेलने भूटान देशस्य प्रधानमन्त्री दाशो शेरिंग तोबगे इत्येषः, फिजी देशस्य च उपप्रधानमन्त्री मानोआ कामिका मिका इत्येषः अपि सम्मिलितौ भवतः। इतः पूर्वं केन्द्रीय गृहमन्त्री अमित शाहः समारोहं सम्बोधितवान्। एकं विशिष्टं व्यवसायी समूहं विरुध्य उत्कोचस्य आरोपान् अन्यान् च प्रसंगान् आलक्ष्य विपक्षदलस्य कृतकोलाहलस्य मध्ये संसद उभयोः सदनयोः उपवेशनम् अद्य आदिनं यावत् स्थगितं जातम्। शीतकालिक सत्रस्य प्रथमे दिवसे स्थगनस्य अनन्तरं पादोन 12 वादने यदा राज्यसभायाः उपवेशनं पुनः समाप्तं तदा सभापति जगदीप धनखडः विपक्षिदलैः आग्रहं कृतवान् यत् ते सदनस्य कार्याचरणाय सहयोगं यच्छतु इति। परञ्च कोलाहलमध्ये सदनस्य उपवेशनं सम्पूर्णं दिनं यावत् स्थगितम्। सभापतिः उक्तवान् यत् प्रदत्तानि प्रतिवेदानि निर्देशानाम् अनुरूपाणि नैव सन्ति इति। विपक्षस्य नेता मल्लिकार्जुन खरगे इत्येषः व्यवसायी समूहे कथित उक्तोच्चानाम् आरोपाणां प्रसंगेषु वाचनस्य प्रयासं कृतवान्, परञ्च असौ अनुमतिं न प्राप्तवान्। अत्रावधौ कांग्रेस वामदल द्रमुक राजद आपदलानां सदस्यैः कोलाहलं कृतं, येन हि कार्याचरणं पादोन 5 वादनं पर्यन्तं प्रचालितम् एव।
तत्रैव लोकसभायां कार्यचरणस्य अनन्तरं मध्याह्ने 12 वादने कार्याचरणं समारभत। तावत् कांग्रेस समाजवादी पार्टी द्रमुकदलानां सदस्याः उत्कोचम् आधृत्य समवेतस्वरेण कोलाहलं समाचारितवन्तः। कोलाहल मध्ये पीठासीन अधिकारी सदनं स्थगितं कृतवान्। सत्रस्य प्रथमे दिने अद्य साम्प्रतिके समये दिवंगताभ्यां सदस्याभ्यां वसन्तराव चव्हाण, शेख नूरुल इस्लाम इत्येताभ्यां श्रद्धाञ्जलिं प्रदत्ताः। उभयोः सदनयोः उपवेशनं बुधवासरे भविष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी आशां प्रकटितवान् यत् संसदः शीतकालिकं सत्र लाभकारी भविष्यति, अपि च रचनात्मकं विचार-विमर्श अपि भविष्यति। संसदः शीतकालिक सत्रात् पूर्वं वार्ताहरान् सम्बोधयन् श्रीमोदी उक्तवान् यत् इदं सत्रं संविधानस्य 75 वर्षाणां सम्पूर्ति दिवसस्य कारणेन अपि विशिष्टं भविष्यति। हमारे संविधान के 75 साल की यात्रा, 75वें साल में उसका प्रवेश, ये लोकतंत्र के लिए बहुत ही उज्जवल अवसर है। और कल संविधान सदन में सब मिलकर के इस संविधान के 75वें वर्ष की शुरुआत करेंगे। श्रीमोदी प्रोक्तवान् यत् इदं सत्रं लोकतन्त्राय गरिम्णः प्रपूरितम् ऐतिहासिकं भविष्यति। विपक्षस्य आलोचनां कुर्वन् प्रधानमन्त्री अग्रे उक्तवान् यत् जनताद्वारा अस्वीकृता प्रचिताः च जनाः अव्यवस्थाम् एव जनयन्ति। श्रीमोदी अवदत् यत् विश्वमञ्चे देशाय अद्य यः दुर्लभः अवसरः प्राप्तः तस्य लाभः स्वीकरणीयः। भारत की संसद से वो संदेश भी जाना चाहिए कि भारत के मतदाता उनका लोकतंत्र के प्रति समर्पण, उनका संविधान के प्रति समर्पण, उनका संसदीय कार्य पद्धति पर विश्वास, संसद में बैठे हुए हम सबको जनता जनार्दन की इन भावनाओं पर खरा उतरना ही पड़ेगा। लोकसभा अध्यक्षः ओम बिरलाः केषाञ्चित् वर्गाणाम् आरोपाणां खण्डनं कृतवान् यत् संविधानं संकटे अस्ति इति। असौ अवदत् यत् अत्र संकीर्ण मानसिकता न स्वीकरणीया। मंगलवासरे संविधान दिवसात् पूर्वम् आकाशवाण्या सह विशिष्टे साक्षात्कारे श्री बिरलाः प्रोक्तवान् यत् संविधानं देशस्य जनैः सम्बद्धम् अस्ति, समाजस्य च प्रत्येकवर्गः अस्मिन् विश्वासं करोति इति। सभी समाज के व्यक्ति संविधान का सम्मान करते हैं, संविधान की मूल भावना, विचार और विश्वास भरोसा करते हैं। इसलिए मेरा मानना है कि सबको इसको राजनीतिक दृष्टि से नहीं देखना चाहिए। ये संविधान सबका है, संविधान 140 करोड़ जनता का है। प्रशासनेन भारतस्य संविधानस्य स्वीकरणस्य 75तमवर्षस्य स्मरणार्थं वर्षपर्यन्तम् उत्सवस्य घोषणा कृता, या हि श्वः आरभते। अग्रिमे वर्षे नवम्बर मासस्य 26 दिनाङ्कपर्यन्तं सम्पूर्णे देशे उत्सवः अयं प्रचलिष्यति। अवधेयं वर्तते 1949-1990 वर्षे नवम्बर मासस्य 26 दिनाङ्के भारतस्य संविधान सभा संविधानम् अंगीकृतवती, यत 50-1990 वर्षे जनवरी मासस्य 26 दिनाङ्के प्रवृत्तम् अभवत् इति वार्ताः।